एकात्मतास्तोत्रम् ॐ सच्चिदानन्दरूपाय नमोऽस्तु परमात्मने ज्योतिर्मयस्वरूपाय विश्वमङ्गल्यमूर्तये प्रकृतिः पञ्चभूतानि ग्रहालोका स्वरास्थता दिशः कालश्च सर्वेषां सदा कुर्वन्तु मङ्गलं रत्नाकराधौतपदां हिमालय किरीटिनीं ब्रह्मराजर्षिरत्नाढ्यां वन्दे भारतमातरं महेन्द्रोमलयः सैहो देवतात्मा हिमालय ध्येयोरैवतकोविन्ध्यो गिरिश्चारावलिस्थता सिन्धु ब्रह्मपुत्रश्च गण्डकी कावेरी यमुनारेवा अयोध्या मथुरा माया काञ्ची अवन्तिका वैशाली वैशालीद्वारिका ध्येया पूरीतख्यशिलागया प्रयागः पाटलीपुत्रं विजयानगरं महत् इन्द्रप्रस्थं सोमनाथः तथा तथामृतसरः प्रियं चतुर्वेदः पुराणानि सर्वोपनिषदस्थता रामायणं भारतं च गीतासद्दर्शनानि च जैनागमास्त्रिपिटका गुरुग्रन्थः सताङ्गिरः एष ज्ञाननिधिः श्रेष्ठः श्रद्धेयो हृदि सर्वदा अरुन्धत्यानसूया च सावित्री जानकी सती द्रौपदी कण्णगी गार्गी मीरा दुर्गावतीस्तथा लक्ष्मीरहल्या चेन्नम्मा रुद्रमम्बा सुविक्रमा निवेदिता शारदा च प्रणम्या मातृदेवता श्रीरामो भरतः कृष्णो भीष्मधर्मस्तथार्जुनः मार्कण्डेयो हरिश्चन्द्रः प्रह्लादो नारदो ध्रुवः हनुमाञ्जनको व्यासो वसिष्ठश्च सुकोवलिः दधिजिविश्वकर्माणौ पृथुवाल्मीकिभार्गवः भगीरथश्चैकलव्यो मनुर्धन्वन्तरिस्तथा शिविश्चरन्तिदेवश्च पुराणोद्गितकीर्तयः बुद्धाजिनेन्द्रगोरख्य पाणिनिश्च पतञ्जलिः शङ्करो मध्यनिम्बार्को श्रीरामानुजवल्लभो झूलेलालोऽथ चैतन्यः तिरुवल्लूवरस्तथा नायन्मारालवाराश्च कम्बश्च वसवेश्वरः देवलोरविदासश्च कवीरो गुरुनानकः नरसीस्तुलसीदासो दशमेषो दृढव्रतः श्रीमत् शङ्करदेवश्च बन्धुशायणमाधवो ज्ञानेश्वरस्तुकारामो रामदासः पुरन्दरः विरसा सहजानन्दो रामानन्दस्तथा महान् वितरन्तु सदैवैते दैवीं सद्गुणसम्पदम् भरतर्षिः कालिदासः श्रीभोजो जकणस्तथा सूरदासस्त्यागराजो रसखानश्च सत्कविः रविवर्माभातखण्डे भाग्यचन्द्रः स भूपति कलावन्तश्च विख्यातः स्मरणीया निरन्तरम् अगस्त्यकम्बुकोण्डिन्यो राजेन्द्रश्चोलवंशजः अशोकः पुष्यमित्रश्च खारवेलः सुनीतिमान् चाणक्यचन्द्रगुप्तौ च विक्रमः शालिवाहनः समुद्रगुप्तः श्रीहर्षः शैलेन्द्रोबप्परावलः लाचित् भास्करवर्मा च यशोधर्मा च हुणजित् श्रीकृष्णदेवरायश्च ललितादित्य उद्वलः मोशुनोरीनायकौतो प्रतापः शिबभूपतिः रणजितसिंह इत्येते वीराविख्यातविक्रमः वैज्ञानिकाश्च कपिलः कणादः सुश्रुतस्तथा चरको भास्कराचार्यो मिहिरः सुधि नागार्जुनो भरद्वाज आर्यभट्टो वसुरुधः धेयो वेङ्कटरामश्च विज्ञा रामानुजदया दयानन्दो। रवीन्द्रो राममोहनः रामतीर्थो रवीन्द्रश्च विवेकानन्द उद्यशः दादाभाई गोपबन्धुः तिलको गान्धिरादृतः रमणो मालवीयश्च श्रीसुब्रह्मण्यभारती सुभाषः प्रणवानन्दः क्रान्तिवीरो विनायकः भी ठक्करो भीमरावश्च फूले नारायणो गुरु सङ्घशक्तिप्रणेतारो केशवो माधवस्तथा स्मरणीया सदैवैते नवचैतन्यदायकः अनुक्ताय ये भक्ताः प्रभुचरणसंसक्तहृदयः अनिर्दिष्टवीरा अधिसमरमुद्धस्तरिपवः समाजो धर्तारः सुहितकरविज्ञाननिपुणः नमस्तेभ्यो भूयात् सकलसुजनेभ्यः प्रतिदिनम् इदम् एकात्मतास्तोत्रं स्तोत्रं श्रद्धया यः सदा पठेत् सराष्ट्रधर्मनिष्ठावान् अखण्डं भारतं स्मरेत् भारतमाता की जय